श्रीकृष्णताण्डवस्तोत्रम्। भजे व्रजैकनन्दनं समस्तपापखण्डनम् स्वभक्तचित्तरञ्जनं सदैव नन्दनन्दनम् स्वपिच्छगुच्छमस्तकं सुनादवेणुहस्तकम् अनङ्गरङ्गसारगं नमामि सागरं भजे। मनोजगर्वमोचनं विशालफाललोचनं विघातगोपशोभनं नमामि पद्मलोचनम् करारविन्दभूधरं स्मितावलोकसुन्दरम् महेन्द्रमानधारणं नमामि कृष्णवारणम् कदम्बसूनुकुण्डलं सुचारुगण्डमण्डलम् व्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभम् यशोदया समोदया सकोपया दयानिधिम् युलूकते सुदुस्सहं नमामि नन्दनन्दनम् नवीन गोपसागरं नवीन केलिमन्दिरम् नवीन मेघसुन्दरं भजे व्रजैकमन्दिरम् सदैव पादपङ्कजं मदीयमानसे निजम् ददाति नन्दबालकः समस्तभक्तपालकः समस्तगोपसागरीहृदं व्रजैकमोहनम् नमामि कुञ्जमध्यगं प्रसूनबालशोभनम् दृगन्तकान्तलिङ्गणं सहासबालसङ्गिनम् दिने दिने नवं नवं नमामि नन्दसम्भवम् गुणाकरं सुखाकरं कृपाकरं कृपावनम् सदा सुखैकदायकं नमामि गोपनायकम् समस्तदोषशोषणं समस्तलोकतोषणं समस्तदासमानसं नमामि कृष्णबालकम् समस्तगोपनागरेणिकामकामदायकम् दृगन्तचारुसायकं नमामि वेणुनायकम् भवो भवावतारकं भवाब्धिकर्णधारकम् यशोमते किशोरकं नमामि दुग्धचोरकम् विमुग्धमुग्धगोपिका मनोजदायकं हरिम् नमामि जम्बुकानने प्रबुद्धवह्निपायनम् यथा तथा यथा तथा तथैव कृष्ण सर्वदा मया सदैव गीयतां तदा कृपा विधीयताम् मया सदैव गीयतां तथा कृपा विधीयताम्। इति श्रीकृष्णताण्डवस्तोत्रम् सम्पूर्णम्।